संस्कृतभाषी रे चटका गगने विहरति त्वं विहगा। संस्कृतभाषी रे चटका गगने विहरति त्वं विहगा। सुमनसभाषां पठितुम् इच्छुः भाषितुमिच्छुः अहमस्मि। विश्वज्ञाननिधिं प्राचीनां पाठय मां संस्कृतभाषां। संस्कृतभाषी रे चटका गगने विहरति त्वं विहगा। दशदिनात्मकं शिबिरं भवति मम नीडस्याधः मित्रा। रचयतु वाक्यं तत्रागच्छतु पाठयामि संस्कृतभाषां। संस्कृतभाषी रे चटका गगने विहरति त्वं विहगा। पुस्तकलेखनमेवं पठनं नैव भवति गृहकार्यमपि। शुल्कः संस्कृतभाषणमेव पाठयामि संस्कृतभाषां। संस्कृतभाषी रे चटका गगने विहरति त्वं विहगा। संस्कृतभाषी रे चटका गगने विहरति त्वं विहगा।